इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका लता। आदौ मुख्य वार्ताः। संसदः आयव्यय पत्रक सत्रम् अद्य प्रभृति समारब्धम्। द्वयोः सदनयोः संयुक्त सत्रम् राष्ट्रपतिः रामनाथ कोविन्दः सम्बोधितवान्। राष्ट्रपतिना कोविन्देन गणतन्त्र दिवसावसरे राष्ट्रिय ध्वजस्य अपमान गणतन्त्र दिवसस्य चानादर घटना दुर्भाग्यपूर्णा प्रोदीरिता। संसदः इदं सत्रं जनानाम् आकांक्षानुरूपं भविष्यतीति प्रधानमन्त्रिणा नरेन्द्रमोदिना विश्वासः प्रकटितः। संसदि अद्य प्रस्तुता आर्थिक सर्वेक्षणस्य प्रतिलिपिः अपि च बीटिंग द रिट्रीट कार्यक्रमस्य समापन समारोहस्य आयोजनं साम्प्रतं नवदिल्ल्याः ऐतिहासिके विजय चौक स्थले। कोरोना महामार्याः प्रतिसंघर्षे देशः ऐक्यभावनया युध्यति। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। वार्ताः विस्तरेण। संसदः आयव्ययपत्रकसत्रम् अद्य प्रभृति समारब्धम्। द्वयोः सदनयोः संयुक्तसत्रं राष्ट्रपतिः रामनाथकोविन्दः सम्बोधितवान्। निजसम्बोधने राष्ट्रपतिः प्रावोचत् यत् संविधानम् अस्मभ्यम् अभिव्यक्तेः स्वतन्त्रतायाश्च अधिकारं प्रयच्छति। सममेव एतत् अपेक्षते यत् नागरिकाः विधिव्यवस्थामपि तावदेव निष्ठाभावेन अनुपालयन्तु। अत्रान्तरे राष्ट्रपतिना कोविन्देन गणतन्त्रदिवसावसरे घटिता घटना दुर्भाग्यपूर्णा प्रोदीरिता। प्रोक्तं यत् राष्ट्रियध्वजस्य अपमानं गणतन्त्रदिवसस्य चानादरं न सहिष्यते। राष्ट्रपतिः सविशेषं न्यगादीत् यत् संसदः विगते सत्रे पारितस्य कृषिसम्बद्ध विधेयकत्रयस्य उद्देश्यं कृषकाणां साहाय्योपपादनम् अस्ति। संशोधित विधेयकस्य प्रवर्तनानन्तरं दशकोटितोप्यधिकाः कृषकाः लाभान्विताः सन्ति। इममेव लाभं वीक्ष्य अनेकैः राजनीतिकदलैः कृषिविधेयकानि समर्थितानि। यद्यपि उच्चतमन्यायालयेन संशोधित विधेयकानां प्रवर्तने साम्प्रतं रोधादेशः प्रकल्पितः अस्ति। प्रशासनं च सम्बद्धप्रकरणे न्यायालयेन प्रख्यापितस्य निर्णयस्य सर्वथा सम्मानं करिष्यति। एतदतिरिच्य कोरोना महामार्याः नियन्त्रणाय केन्द्रप्रशासनेन विहिताः पदक्रमाः राष्ट्रपतिना प्रशंसिताः। राष्ट्रपतिना प्रोक्तं यत् संकटकाले अस्मिन् प्रतिवेशिदेशेभ्यः भारतं निःशुल्कं कोरोना सूच्यौषधम् उपलम्भयति। इत्थं च राष्ट्रं मानवतां प्रति स्वीयं उत्तरदायित्वं निर्वहति। एतदतिरिच्य राष्ट्रहिताय प्रशासनेन विधीयमानाः पदक्रमाः अपि राष्ट्रपतिना मुक्तहृदयेन प्रशंसिताः। राष्ट्रस्य हितदिशि महिलानां भूमिकापि राष्ट्रपतिना कोविन्देन महत्वपूर्णा समुदीरिता। अपरत्र तेनोक्तं यत् जम्मूकश्मीरात् विशिष्टस्य अनुच्छेदस्य अपाकरणानन्तरं प्रदेशवासिनः भूयोऽपि सशक्ताः जाताः। ते नवाधिकारं प्राप्नुवन्ति। युगपदेव अयोध्यायां प्रचल्यमानस्य राममन्दिरभव्यनिर्माणकार्यस्यापि राष्ट्रपतिः उल्लेखम् अकरोत्। असौ देशे समायोक्ष्यमाणे अमृतमहोत्सवस्य विषयम् अपि समसूचयत्। अवधेयं यत् सदनयोः संयुक्तसत्रे कृषिसम्बद्ध विधेयकम् अधिकृत्य राष्ट्रपतिना प्रदत्तम् अभिभाषणं कांग्रेस वामपन्थिदले समेत्य अनेकैः विपक्षिदलैः बहिष्कृतम्। अत्रान्तरे द्वयोः सदनयोः कार्यप्रणाल्याः सुचारु संचालनाय केन्द्रप्रशासनेन श्वः सर्वदलीयम् उपवेशनम् आकारितम् अस्ति। प्रधानमन्त्री नरेन्द्रमोदी अवोचत् यत् एतद्दशकं भारतस्य उज्ज्वलभविष्याय महत्वपूर्णं विद्यते। अस्य च पूर्णोपयोगं कुर्वन्तः वयं राष्ट्रसम्बद्धप्रकरणेष् अपि चर्चां कुर्याम। संसदि आयव्यय संकल्पना सत्रस्य प्रारम्भात् प्राक् वार्ताहरैः सह भाषमाणः श्रीमान् मोदी प्रावोचत् यत् देशस्य पुरस्तात् स्वाधीनता सेनानीनां स्वप्नपूरणस्य कालः आगतः अस्ति। श्रीमता मोदिनोक्तं यत् संसदः इदं सत्रं दशकस्यास्य प्रारम्भिकवर्षे प्रारभते। यदि वित्तमन्त्रिणा कोविडकाले प्रदत्तानि साहाय्यधनप्रकल्पानि गणयामश्चेत् अस्मिन् वर्षे पञ्च लघु आयव्ययपत्रकाणि प्रस्तुतानि।
प्रधानमन्त्री नरेन्द्रमोदी विश्वासं प्रकटितवान् यत् संसदः इदं सत्रं जनानाम् आकांक्षानुरूपं भविष्यति इति। राष्ट्रपतेः रामनाथकोविन्दस्य अभिभाषणस्य प्रतिलिपिः अद्य लोकसभायाः उत्पीठिकायां राज्यसभायाः उत्पीठिकायां च संरक्षिता। वित्तमन्त्री निर्मलासीतारमणः अपि संसदि आर्थिक सर्वेक्षणं प्रस्तुतवती। लोकसभायां सर्वेक्षणस्य प्रतिलिपिः कांग्रेस डीएमके वामपन्थिदलानां च विरोधस्य मध्ये प्रस्तुता। लोकसभायां दिवंगताः सुरेश अंगाणी, रामविलास पासवानः, तरुण गोगोई, मोतीलाल वोराः, जसवंत सिंहः, अहमद पटेलः प्रभृतयश्च नेतारः यथाविधि स्मृताः। राज्यसभायामपि त्रयः वर्तमानसदस्याः, एकादश पूर्वसदस्याः, ये दिवंगताः ते यथाविधि स्मृताः। अधुना उभयोः सदनयोः कार्यं सोमवासरतः प्रारप्स्यते। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीय तत्रांशे अपि उपलब्धो भविष्यति। देशे विहितम् आर्थिक सर्वेक्षणानुसारम् अग्रिम वित्तवर्षे सकल गृहोत्पादस्य विकास प्रतिशतता 11% अनुमिता अस्ति। अस्मिन् प्राशासनिक व्यये वृद्धिकारणात् अर्थव्यवस्थायाः विकास प्रतिशततायां परिष्कारो भविष्यति। वित्तमन्त्री निर्मला सीतारमणः अद्य लोकसभायां 2020-21 आर्थिक सर्वेक्षणं प्रस्तुतवती। सर्वेक्षणे उक्तमस्ति यत् निर्यातद्वारा प्राशासनिक उपभोगे वृद्धिद्वारा च अर्थव्यवस्थायाम् अपचितिः स्थगिता भविष्यति। वर्तमान वित्तवर्षे सकल गृहोत्पाद प्रतिशतता 7.7% अनुमानिता अस्ति। प्रशासनं ब्रूते यत् देशव्यापि कोरोना सूच्यौषधाभियानान्तर्गतं साम्प्रतं यावत् भूयोऽपि 28,000,000+ लाभार्थिनः सूच्यौषधं प्राप्तवन्तः। देशे कोरोना संक्रमितानां स्वस्थता प्रतिशतता समेध्य 96.96% संवृत्ता। विगते 24 होरावधौ 20,000+ रोगिणः आरोग्यं प्राप्तवन्तः। स्वास्थ्यमन्त्रालयानुसारं 95,000+3,00,000 जनाः प्रागेव चिकित्सालयेभ्यो विमुक्ताः। तत्रैव देशे संक्रमितानां सक्रिया संख्या प्रायः 170,000+1,00,000 वर्तते। अपरत्र भारतीय चिकित्सानुसन्धान परिषद ब्रूते यत् गते अहोरात्रावधौ विभिन्नासु प्रयोगशालासु 50,50,000 जनानां कोरोना परीक्षणं विहितम्। बांग्लादेश प्रशासनेन शैक्षणिक संस्थानानि 14 दिनांकं यावत् पुनरपि पिहितानि। पूर्वम् एतेषां पिधानस्य निर्णयः 21 दिनांकं यावत् विहितः आसीत्। शिक्षामन्त्रालयस्य वक्ता अवोचत् यत् कौमी मदरसा शिक्षणालयाः एतस्य आदेशस्य अनुपालनं न विधास्यन्ति। बांग्लादेशे शिक्षणसंस्थानानि गतवर्षे मार्चमासस्य 17 दिनांकात् पिहितानि सन्ति यदा कोरोना संक्रमणस्य बांग्लादेशे प्रथमं प्रकरणं पुष्टिंगतम् आसीत्। चतुर्दिवसात्मकस्य गणतन्त्र दिवस समारोहस्य समापन कार्यक्रम बीटिंग द रिट्रीट इत्याख्य साम्प्रतं नवदिल्ल्या ऐतिहासिके विजय चौक स्थले समायोज्यते। रक्षामन्त्रालयेन विज्ञापितं यत् प्रवर्तमाने वर्षे भारतीय लयताल समन्वित ध्वनि समारोहस्य शोभां सुतरां संवर्धयिष्यति। यतोहि थल जल वायुसेनाया अथ केन्द्रीयारक्षिबलस्य 26 समूहा विशिष्टान् संगीत समन्वितान् मनोरंजकान् कार्यक्रमान् प्रस्तोष्यन्ति। अन्ते मुख्यवार्ताः पुनरेकवारं श्रूयन्ताम्। संसद आयव्ययपत्रक सत्रम् अद्य प्रभृति समारब्धम्। राष्ट्रपतिना कोविन्देन गणतन्त्र दिवसावसरे राष्ट्रिय ध्वजस्य अपमान गणतन्त्र दिवसस्य चानादर घटना दुर्भाग्यपूर्णा प्रोदीरिता। संसद इदं सत्रं जनानाम् आकांक्षानुरूपं भविष्यतीति प्रधानमन्त्रिणा नरेन्द्रमोदिना विश्वास प्रकटित।